एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषाम् भवायामरसिंहानामतिवीर्यबलान्विता ब्रह्मेश गुहविष्णोनाम् तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकायुः यस्य देवस्य यद्रूपै यथा भूषणवाहनम् तद्वदेव हि तच्छक्तिरसुरान् योद्धुमाययौ हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलुः आयाता ब्रह्मणः ब्रह्माणि साभिधीयते माहेश्वरी वृषारूढ त्रिशूलवरधारिणी महाहिवलया प्राप्त चन्द्ररेखाविभूषण कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्याययौ दैत्यानम्बिकागुहरूपिणी तथैव वैष्णवे शक्तिर्गरुडोपरि संस्थितान् शङ्खचक्रगदाशार्ङ्गखड्गहस्ताभ्युपाययौ यज्ञवाराहमतुलम् रूपय्या बिभ्रतो हरेः शक्तिः साप्याययौ तत्र वाराहीम् बिभ्रतीतनुम् नारसिंहीनृसिंहस्य बिभ्रती सदृशं वपुः प्राप्ता प्तात्तत्र सटाक्षेपक्षिप्तनक्षत्रसंहतिः वज्रहस्ता तथैवैन्द्रिगजराजोपरिस्थिता प्राप्ता सहस्रनयना यथाशक्रस्तथैव सा